ಶ್ರೀ ನೃಸಿಂಹ ಅವತಾರ ಚೂರ್ಣಿಕ ವಿಷ್ಣುವಿನ ಅರ್ಧ ಮನುಷ್ಯ ಅರ್ಧ ಸಿಂಹ ಅವತಾರವಾದ ಭಗವಾನ್ ನರಸಿಂಹನನ್ನು ಸ್ತುತಿಸುವ ಶ್ಲೋಕ ಇದು ಮತ್ತು ಇದನ್ನು ಪಠಿಸುವವರಿಗೆ ಹಲವಾರು ಅನುಕೂಲಗಳನ್ನು ನೀಡುತ್ತದೆ ಈ ಅನುಕೂಲಗಳಲ್ಲಿ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಭಯ ಮತ್ತು ಅಡೆತಡೆಗಳನ್ನು ತೆಗೆದುಹಾಕುವುದು ಮತ್ತು ವರಗಳನ್ನು ನೀಡುವುದೂ ಸೇರಿವೆ ಇದು ನರಸಿಂಹನ ಉಗ್ರ ಆದರೆ ಪರೋಪಕಾರಿ ಶಕ್ತಿಯನ್ನು ಆಹ್ವಾನಿಸುತ್ತದೆ ಎಂದು ನಂಬಲಾಗಿದೆ ಇದು ಭಕ್ತರಿಗೆ ಶಕ್ತಿ ಮತ್ತು ಧೈರ್ಯವನ್ನು ನೀಡುತ್ತದೆ ಶ್ರೀ ನೃಸಿಂಹಾವತಾರ ಚೂರ್ಣಿಕ ಇಥಾನವೇಂದ್ರ ಹಿರಣ್ಯ ಕಶಿಪು ಪರಿಗೃಹ್ಯಮಾಣ वैरानुबन्धजाज्वल्यमान रोषानलः रोषानलजङ्घन्यमानविज्ञानविनयः विनय गाम्भीर्यजेगीयमानः हृदयः हृदय तामसगुणचङ्क्रमाणस्थैर्यो भूत्वा विस्रम्भेण ह्रङ्कृत्य बालम् प्रह्लादम् परमभागवतम् धिक्थ्य भगवन्तम् श्रियः पतिम् अस्मिन् स्तम्भे दर्शयेति कनत्कनकमयकङ्कणाक्रेङ्कारशब्दपूर्वकम् धिग्धम् दि दन्तभेदनपाटवप्रशस्तेन हस्तेन सभामण्डपस्तम्भे प्रताडिते प्रक्षुभितपरविदलितदशदिगन्तात् तन्महास्तम्भात् बम्भज्यमानात् प्रोद्भूत्यै जञ्झन्यमानै प्रलयवेला सम्भूत सप्तस्कन्दभन्धुरसमीरणसङ्घटित घोररजोगश्यमान महाबलाहकवर्ग निर्गत निबिडनिष्ठुरदुस्सह निर्घात स्फटस्फटध्वनिप्रमुखभयङ्करारवपुञ्ज्यै परिव्याप्त्यै निरवकाशम् आकाशकुहरान्तरालेषु परिपूरितेषु प्रक्षुभितप्रकम्पित स्वस्वस्थानतया परवश्यै नितान्तधोधूयमानहृदयै पितामहमहेन्द्रवरुण वायुशिखिमुख चराचर जन्तुजालै सः ब्रह्माण्डकटाहेषु परिस्फोटितेषु भगवान् श्रियः पतिः श्रीमन्नारायण भक्तनामभयङ्कर दुष्टनिग्रह शिष्टपरिपालनक्षमा शरणागतवत्सल प्रफुल्लपद्मयुगलसङ्काशभास्वर चक्रचापहलकुलिशजलचररेखाङ्कितचारुचरणतलः चारुचरणतलः विश्वविश्वम्भराभार धौरेय दिक्कुम्भिकुम्बिनसकुम्बिनीधर कूर्बाकुलशेखर जलराशिजातशुण्ढालशुण्ढादण्डमण्डितप्रकाण्डप्रचण्ड महोरुस्तम्भयुगल घणघणायमानमणिकिङ्किणीकणमुखरितमेखलावलयवलयित पीताम्बरपरिशोभितकटिप्रदेश निर्जननिम्नगावर्तवर्तुलकमलाकर गम्भीरनाभिविवरः कुलाचलसानुभागसदृशकर्कष दुर्जन दनुज धैर्यलतिका लयमान रक्षो राजवक्षो भाग विषङ्कटक्षेत्रविलेखन चङ्गलाङ्गलायमान् शरणागतनयन चकोरचन्द्ररेखायमान प्रतिमान भासमान निशातन खरतर मुखनकर। शङ्खचक्रगदा खड्गकुन्ततोमरप्रमुख नानायुध महितमहोत्तुङ्गमहीधरशृङ्गसन्निब वीरसागरवेलाय मालिका विराजमान निरर्गलानेकशतभुजार्गलः मञ्जुमञ्जीरमणिपुञ्जरञ्जित भूषणभूषित त्रिवलियुतशिखरी शिखराभ परिणब्धबन्धुरकन्दरः प्रकम्पनकम्पितपारिजातपादपपल्लवप्रतीकाशकोपावेश सञ्चलिताधरः शरत्खालमेघजालमध्य दगद्दगायमानतटिल्लतासमान देदीप्यमानदंष्ट्राकुरः कल्पान्तकालसकलभुवनग्रसनविलसन विजृम्भमान सप्त जिह्वा जिह्वा तरल तरायमान विभ्राजमान जिह् मेरुमन्दरमहागुहान्तराळविस्तार विपुलवक्त्र नासिकारन्द्रः नासिकारम् द्रनिःसरन्निबिडनिश्वास निकरसङ्घटन्न सङ्क्षोभित सन्तप्त्यमानसप्तसागरः पूर्वपर्वतविद्योतमानखव्योतमण्डलसदृक्षसमञ्चितलोचनः लोचनाञ्चलसमुत्कीर्यमाणविलोल किलाभिल विस्फुलिङ्गवितान रो ध्यमानतारकाग्रहमण्डलः शक्रचापसुरुचिरादभ्रमहाभ्रूलताभन्धबन्धुरभयङ्करवदनः घनतरगण्डशैलतुल्यकमनीयगण्डभागः सन्ध्यारागर धाराधर मालिकाप्रतिम महाभ्रङ्कशतन्त पटुतर सटाजालः सटाजाल सञ्चाल सञ्जात डोलायमान वैमानिक निष्कम्पित शङ्खवर्ण महोर्ध्वकर्णः मन्थदण्डायमान मन्दर वसुन्धराधर परिभ्रमणवेग समुत्पद्यमान वियन्मण्डलमण्डित सुधाराशिकल्लोल शीकराकारभासुरकेसरः पर्वाखौर्वशिशिरकिरणमयूख गौरतनूरः निजगर्जानिनदनिर्दलितकुमुद सुप्रतीक वामने प्रमुख दिगिभराजकर्णकोटरः धवलधराधर दीर्घ दुरवलोकनीय दिव्य देहः देहप्रभापटलनिर्मर्थ्यमान परिपन्थि यातु निकुरुम्ब निकुरुम्बगर्वान्धकारः प्रह्लादहिरण्यकशिपुरञ्जनभञ्जननिमित्तान्तरङ्गबहिरङ्ग जेगीयमान करुणावीररससंयुतः महाप्रभाव श्रीनारायण नरसिंहः नारायणवीरसिंहः नारायण क्रूरसिंहः नारायण दिव्यसिंहः नारायणव्याघ्रिंहः नारायणपुच्छसिंहः नारायणपूर्णसिंहः नारायण रौद्रसिंहः भीषणभद्रसिंहः विह्वलनेत्रसिंहः बृंहितभूतसिंहः निर्मलचित्रसिंहः निर्जितकालसिंहः कल्पितकल्पसिंहः कामदकामसिंहः भुवनैकपूर्णसिंहः कालाग्निरुद्रसिंहः अनन्तसिंहराजसिंहः जयसिंहरूपसिंहः नरसिंहरूपसिंहः रणसिंहरूपसिंहः महासिंहरूपसिंहः भयङ्कररूपसिंहः हिरण्यकशिपुहारीसिंहः प्रह्लादवरदसिंहः भक्ताभीष्टदायिसिंहः लक्ष्मीनृसिंहरूपसिंहः अत्यद्भुतरूपसिंहः श्रीनृसिंहदेवः आत्मनः सकलभुवनव्याप्तिम् निजभृथ्यभाषितम् च सत्यम् विधातुम् प्रपन्नरक्षणाय परिस्फोटित तन्महास्तम्भे पर्यब्दृश्यत पर्यब्दृश्यत इति श्रीनृसिंहावतारचूर्णिका